शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। विश्वं विष्णुर्वषट्कारो भूतभर्भवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावन। भूतात्मा परमात्मा च मुक्तानां परमागति अव्यय पुरुष साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिर्व्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर। स्वयंभूशम्भुरादित्यपुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरो ध्रुवः। अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतघ्नधृतिरात्मवान्। सुरेश शरणं शर्म विश्वरेता प्रजाभः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धसिद्धि सर्वादिरच्युतः वृषाकपिरमे आत्मा सर्वयोगगिनिसृतः। वसुरः सुमना सत्यसमात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो विषकर्मा विषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विषयोनिशुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारो महातपा। सररगः सर्वविद्भानुर्विष्कक्सेनो जनार्दन वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवि। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिज अनघो विजयो जेता विष्णुयोनिर्विभुः। रुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरहा माधनो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश अपुः श्रीमान् मे आत्मा महाद्रिदृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्यु सर्वदृक् सिंह सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः। निमिषो निमिष स्रग्वी वाचस्पतिरुदारधिः। अग्रणीर्ग्रामणी श्रीमान्यायो नेता समीरण। सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपा। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दन। अहः संवर्तको वह्निर्निलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। रद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामकामप्रदः प्रभु। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृष। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधर। अच्युतः प्रथितः प्राणप्राणदो वासवानुजः। अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्द स्कन्दधरो धुर्यो वरदो वायुवाहन। वासुदेवो बृहद्भानुरादिदेव पुरन्दर। अशोकस्तारणस्तारा शूरशौरिर्जनेश्वर। अनुकूलशतावर्ता पद्मी पद्मनिवेक्षण। पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत्। मरद्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वज। अतुलः शरभो भीमः समयज्ञो हवीररि। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जय। विक्षरो रोहितो मार्गो हेतुर्दामोदरसः। महीधरो महाभागो वेगवानमिताशनः। उद्भव क्षोभनो देव श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुव। परद्धिः परमस्पष्टस्तुष्टपुष्ट शुभेक्षण। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणप्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षज। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिण। विस्तारस्थावरस्थाणो प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षम क्षाम समीहनः। यज्ञैज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारण। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर। धर्मगुप्धर्मकृत् धर्मी सदसक्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्थसिंहो भूतमहेश्वर। आदिदेवो महादेवो देवेशो देवभृद्गुरु। उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिण। सोमपोऽमृतपः सोमः पुरुजित् पुरुषोत्तमः। विनयो जयः सत्यसन्धो दाशारः सात्वतां पति। जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः। अम्भोनिधिरनन्तात्मा महोदधिश्रियोऽन्तक। अजो महारः स्वाभाव्यो जितामित्र प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्ग कृतान्तकृत्। महावराहो गोविन्द सुषेण कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधर। वेदास्वाङ्गोजित कृष्णो दृढः सङ्कर्षणोच्युत। वरुणो वारुणो वृक्ष पुष्कराक्षो महामना। भगवान् भगहान् नन्दी वनमाली हलायुध। आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तम। सुधन्वा खण्ड परशुरदारुणो द्रविणप्रद। दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निज। त्रिसामा सामगः सामनिर्वाणं भेषजं भिषक्। संन्यासकृच्छमशान्तो निष्ठा शान्ति परायणम्। शुभाङ्ग शान्तिद स्रष्टा कुमुद कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवः। श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवर। श्रीदः श्रीशः श्रीनिवास श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः। स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः। उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमिनिहावीर शौरि शूरजनेश्वर। त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः। कामदेव कामपाल कामीकान्त कृतागम। अनिर्देश्यवपुर्विष्णुर्वीरोऽनन्तो धनञ्जय। ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रिय। महाक्रमो महाकर्मा महातेजा महोरग। महाक्रतुर्महायज्वो महायज्ञो महाहवि। सव्यस्तव प्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णपूरयिता पुण्य पुण्यकीर्तिर्नामय। मनोजवस्तीर्थकरो वसुरेता वसुप्रद। वसुप्रदो वासुदेवो वसुर्वसुमनाहवे। सद्गति सत्कृति सत्ता सद्भूति सत्परायण। शूरसेनो यदुश्रेष्ठसन्निवास सुयामुन। भूतावासो वासुदेवः सर्वासु निनयो नलः। दर्पहा दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एकोनैकः सवः कः किं यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमः शून्यो घृताशिरचलश्चल। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्य सत्यमेधाधराधर। तेजो वृषो द्युतिधर सर्वशस्त्रभृतां वर। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रज। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गति। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धन। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भव सुन्दर सुन्दो रत्ननाभः सुलोचन। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वर। महारदो महागर्तो महाभूतो महानिधि। कुमुदः कुन्दर कुन्दः पर्जन्यः पावनो निलः। अमृताशोऽमृतवपु सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः। न्यग्रोधोदुम्बरोऽश्वत्थश्चाणुरान्ध्रनिषूदन। सहस्रर्चि सप्तजिह्व सप्तेधा सप्तवाहनः। अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः। अनुर्बहत्कृशस्थूलो गुणं निर्गुणो महान्। अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धन। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः। अभिप्राय प्रियार्होर्ह प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योति सुरुचिरुतभुक् विभुः। रविर्विरोचनः सूर्य सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात्सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणक्षमिणां वरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः। चतुरश्रो गभीरात्मा विद्दिशो व्यादिशो दिश। अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गद। जननो जनजन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवः पणः। ब्रह्माणं प्राणनिलय प्राणभृत् प्राणजीवन। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिग। भूर्भुवस्वस्तरुस्तार सविता प्रपितामह। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधन। यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनि स्वयं जातो वैखान सामगायन। देवकीनन्दन स्रष्टा क्षितीश पापनाशन। शङ्खभिन्नन्दकी चक्री शारङ्गधन्वा गदाधर। रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुध। सर्वप्रहरणायुध। ॐ नमः इति।